हाँ। श्री गुरुभ्यो नमः। परमगुरुभ्यो नमः। पूर्वगुरुभ्यो नमः। श्रीमदानंदतीर्थ भगवत्पादाचार्य गुरुभ्यो नमः। श्री वेदव्यासाय नमः। शुक्लांबरधरं विष्णुं शशिवर्णं चतुर्भुजं प्रसन्नवदनं ध्यायेत् सर्वविघ्नोपशान्तये। सर्वविघ्नप्रशमनं सर्वसिद्धिकरं परं सर्वजीवप्रणेतारं वन्दे विजयदं हरिं लक्ष्मीनारायणं वन्दे तद्भक्तप्रवरो हि यः श्रीमदानन्दतीर्थाख्यो गुरुस्तञ्चरमाम्यहम्। वेदे रामायणे चैव पुराणे भारते तथा आदावन्ते च मध्ये च विष्णुः सर्वत्र गीयते। रमापतिं पूर्णगुणं मुकुन्दं व्यासं च विज्ञानसहस्रभानुं पूर्णप्रबोधं च सुतत्वदीपं क्रमाद्गुरुंश्च प्रणमामि मूर्ध्ना। नारायणं निखिलपूर्णगुणैकदेहं निर्दोषम् आप्यतममप्यखिलैः सुवाक्यैः अस्योद्भवादिदम् अशेषविरेरतोऽपि वन्द्यं सदा प्रियतमं सन्नमामि। श्रियः पत्ये नित्या अगणितगुणमाणिक्यविशदप्रभाजालोल्लासोपसकलावद्यतमसे जगज्जन्मस्थेमप्रलयजनाशीलोपुषे नमो अशेषाम्नाय स्मृतिहृदयदीप्ताय हरये। येन प्रादुरभाविभूमिवलये व्यस्तारिगोसन्ततिः प्राबोधिश्रुतिपङ्कजं करुणया प्राकाशितत्वं परं ध्वान्दं ध्वंसमनाय साधुनिकरश्चाकार्य सन्मार्गगः तेन व्यासदिवाकरेण सततं मात्याजिमे मानसं व्याप्तिर्यस्य निजेन निजेन महसा पक्षे सपक्षे स्थितिः व्यावृत्तिश्च विपक्षतोत विषये शक्तिर्न वै भाजिते नैवास्ति प्रतिपक्षयुक्तिरतुलं शुद्धं प्रमाणं समे भूयात् तत्त्वविनिर्णयाय भगवान् आनन्दतीर्थो मुनिः। भवति यदनुभावात् एडमूकोऽपि वाग्मी जडमतिरपजन्तुर्जायते प्रज्ञमौलिः सकलवचनचेतो देवता भारती सा मम वचसि निधत्तां सन्निधिं मानसे च रमानिवासोचितवासभूमिः सन्न्यायरत्नावलिजन्मभूमिः वैराग्यभाग्यो मम पद्मनाभ तीर्थामृताब्धिर्भवताद्विभूत्यै प्रतिवाक्यं वैराग्यभाग्यो मम पद्मनाभ तीर्थामृताब्धिर्भवताद्विभूत्यै श्रीमदक्षोभ्यतीर्थाख्यान गुरुते उपदिष्टे गुरून् पदवाक्यप्रमाणज्ञान् प्रतिवादिमदच्छिदः श्रीमदक्षोभ्यतीर्थाख्यान उपदिष्टे गुरून् मम श्रीमदानन्दतीर्थार्य सन्मनः सरसी भुवि अनुव्याख्याननलिने सञ्चरीकदिमने मिनः न शब्दाब्दौ गाढाः न च निगमचर्चासु चतुराः न च न्याये प्रौढाः विदितवेद्या अपि वयं परं श्रीमत्पूर्ण प्रमदिगुरुकारुण्यसरणिं प्रपन्नाः मान्याः स्मः किमपि च वदन्तोऽपि महताम्। सूत्रांशुभिः तमांसि विदस्य वस्तूनि यः परीक्षयते स जयति सात्यवते यो हरिः अनुवृत्तः न स प्रेष्ठः। इदानीम् अथातो ब्रह्मजिज्ञासा इति सूत्रस्य या पीठिका आसीत् सा पीठिका इदानीं समाप्ता। अनन्तरम् अथातो ब्रह्मजिज्ञासा इत्यत्र अत्र सूत्रस्य सूत्रस्थितपदानाम् अर्थः को भवति इति तस्य अर्थस्य विवरणमपि गोविन्दभाष्ये कृतमस्ति। अथातः शब्दौ आनन्तर्य हेतुभूतो हेतुभावयोर्भवतः इत्युक्तम्। अथ शब्दस्य आनन्तर्यम् इत्यर्थः। अनन्तरम् अतः
अतः इत्यस्य हेतोः इत्यर्थः। हेतोः इत्यस्य कारणात्। किं कारणं वर्तते इति चेत् मोक्षाख्यफलसद्भावात् इत्यर्थः। मोक्षरूपफलं भवति, अतः अनन्तरं मोक्षरूपफलसद्भावात् ब्रह्मजिज्ञासा कर्तव्या इति अक्षरयोजना अत्र लिखितम्। विधिना अधीतवेदस्य आपाततो अधिगततदर्थस्य आश्रम सत्यादिभिश्च विमृष्टसत्त्वस्य लब्धतत्त्ववित्प्रसङ्गस्य अथ तत्प्रसङ्गानन्तरम् अतः काम्यकर्माणि परिमितनित्यफलानि ब्रह्मस्वरूपं तु ज्ञानलभ्यम् अक्षय अनन्तचित्सुखं नित्यज्ञानादिगुणकं नित्यसुखहेतुः इति प्रत्ययात् काम्यं कर्म प्रहाणपुरस्सराः चतुर्लक्षण्याः जिज्ञासा युक्ता इत्यर्थः। एतदुक्तं ननु अधीतवेदादेव तत्त्वदवगतिः स्यात् अध्ययनस्य अर्थावबोधनपर्यन्तत्वात्। ततः तत्प्रहाणे तदुपासने च धीः प्रवर्तते। किमनया चतुर्लक्षण्या इति चेद् उच्यते इत्यपि उक्तं ह्यः। आपाततः प्रतीतात् अर्थात् वास्तवादपि संशयविपर्याभ्यां धीः विभ्रंशते। सोपपत्तिकया तया वक्तव्यं वा? कः? हाँ, तदेव तदेव इदानीं सोपपत्तिकया तया तु अधीतया तौ अतिवर्त्य परमार्थे तस्मिन् असौ स्थिरीभवति इत्यावश्यकं तदध्ययनम् इति उक्तम्। अयमर्थः इति उच्यते। एतावत्पर्यन्तं यदुक्तं तस्य अर्थः कः इति संगृह्य इदानीम् उच्यते। आश्रमकर्माणि चित्तशोधकतया ज्ञानाङ्गानि भवन्ति। तदुच्यते आश्रमकर्माणि सन्ति। ब्रह्मचर्याश्रमे किं कर्तव्यं, गृहस्थाश्रमे, वानप्रस्थाश्रमे, सन्यासाश्रमे किं किं कर्तव्यम् इति कानिचित् कर्माणि तेषां कृते भागवतादिषु ग्रन्थेषु निरूपितानि सन्ति। तेषां कर्मणाम् अनुसारात् तानि कर्माणि अनुसृत्य किम् अस्माभिः मोक्षं प्राप्तुं शक्यते वा इति प्रश्ने न शक्यते। एवञ्चेत् तेषां कर्माणाम् अनुष्ठानम् आवश्यकं वा न वा? आवश्यकम्। एवञ्च तेषाम् आश्रमकर्मणाम् अनुष्ठानेन अस्माकं किं प्रयोजनं? मोक्षः न उपलभ्यते। एवञ्च आश्रमकर्मणाम् अनुष्ठानेन प्रातरः उत्थानं, स्नानादिकं करणीयं, श्रीकृष्णस्य मन्त्रजपकरणम् इत्यादि आश्रमकर्माणि सन्ति। आहारनियमः, चातुर्मास्यनियमः इत्यादि बहूनि कर्माणि सन्ति। तेषां कर्मणाम् आचरणात् अस्माकम् अन्तःकरणशुद्धिः भवति। तदेव प्रयोजनम्। उपवासादिकम् एकादश्याम् उपवासादिकं क्रियते। कृष्णाष्टमी प्रसंगे उपवासः क्रियते। तीर्थक्षेत्राणाम् अटनं क्रियते। तत्र तत्र गत्वा भजनादिकं क्रियते। एतेषां कर्मणां किं फलम् इति चेत् अन्तःकरणस्य शुद्धिः, चित्तशुद्धिः। कर्मणा ज्ञानमातनोति इति वर्तते। अतः एताभिः कर्मभिः किं प्रयोजनम्? एतैः कर्मभिः चित्तशोधः अर्थात् अन्तःकरणस्य शुद्धिः भवति। अन्तःकरणस्य शुद्धिः इत्यस्य अर्थः कः इति चेत् यदा अस्माकं मनसि प्रामाणिकरूपेण
ब्रह्मसूत्राणाम् अध्ययनं करणीयम्, उपनिषदाम् अध्ययनं करणीयम्, तत् ज्ञानं सम्पादनीयम् इति यदा अस्माकं मनसि प्रामाणिकी इच्छा आविर्भवति तदानीम् अस्माकम् अन्तःकरणं शुद्धं वर्तते इत्यर्थः। भगवद्भजनं करणीयं, भगवति प्रार्थना समर्पणीया इति भगवद्विषयक आलोचनादिकं करणीयम् इति यदा मनसि इच्छा भवति तर्हि अस्माकम् अन्तःकरणं किञ्चित् शुद्धं वर्तते इत्यर्थः। यदि अन्तःकरणं शुद्धं न भवति तर्हि एतादृशज्ञानम् एतादृशी इच्छा वा अस्माकं न उदेति, नैव उदयं गच्छति। अतः यदि एवं भवति तर्हि अस्माकम् अन्तःकरणं शुद्धं भवेत्। अन्तःकरणस्य शुद्ध्यर्थमेव बाह्यानि कर्माणि सर्वाणि बोधितानि शास्त्रेषु। तीर्थक्षेत्राणाम् अटनं क्रियते, वृन्दावनस्य दर्शनं, तत्र वासः, भजनादिकं करणीयम् इत्येतत् सर्वं कुतः क्रियते? उपवासादिकं, चातुर्मास्य व्रतस्य अनुसरणं, एतत् सर्वमपि कर्म ज्ञाने परिसमाप्यते। कथं? चित्तशुद्धिद्वारा चित्तशुद्धिं कुर्वन्ति। अतः अन्तःकरणशुद्ध्यर्थम् एतानि कर्माणि इति उच्यते। अनन्तरम् उच्यते आश्रमकर्माणि चित्तशोधकतया ज्ञानाङ्गानि भवन्ति। तदेव उक्तम्। ज्ञानसम्पादनार्थम् अन्तःकरणस्य शुद्धिरावश्यकी वर्तते। तदर्थम् एतानि कर्माणि उपयुज्यन्ते। एतदुक्तम्। भवद्भिरेव एवम् उच्यते वा इति चेत् न, वेदे एतदुक्तम्। किमिति उक्तम्? तमेतं वेदानुवचनेन ब्राह्मणाः विविदिशन्ति यज्ञेन दानेन तपसा अनशनेन इति बृहदारण्यकश्रुतेः। सत्यतपो जपादीनि च सत्येन लभ्यस्तपदा ह्येष आत्मा सम्यक् ज्ञानेन ब्रह्मचर्येण नित्यम् इति मण्डूकश्रुतेः। जप्येनैव च संसिद्ध्येत् ब्राह्मणो नात्र संशयः कुर्यादन्यन्न वा कुर्यान् मैत्रो ब्राह्मण उच्यते इत्यादि स्मृतिश्च। तत्त्ववित् प्रसङ्गः खलु ज्ञानहेतुः। एतत् सर्वम् उच्यते। तत्र बृहदारण्यकश्रुतौ किमुच्यते? तमेतं वेदानुवचनेन ब्राह्मणाः विविदिशन्ति यज्ञेन दानेन तपसा अनशनेन। ब्राह्मणाः तमेतं भगवन्तं वेदानुवचनेन विविदिशन्ति, ज्ञातुमिच्छन्ति इति उक्तम्। तदेव उच्यते। एतं नाम किं? तमेतं। तमेतं नाम तं परमात्मानं। तदेव उच्यते। परमात्मानं वेदानुवचनेन, वेदानुवचनेन परमात्मानं के तोषयन्ति इति चेत् ब्रह्मचारिणः। ब्रह्मचारिणः पुनः वेदानुवचनेन परमात्मानं तोषयन्ति इत्यर्थः। अनन्तरं सर्वम् एकेनैव क्रियते इति न। अनन्तरं दानयज्ञाभ्यां दानं क्रियते, यज्ञादिकम् आचर्यते। यज्ञाचरणे ब्रह्मचारिणाम् अधिकारो नास्ति, केवलं गृहस्थानाम्। अतः दानेन यज्ञेन च भगवन्तम् आराधयन्ति गृहस्थाश्रमिणः इत्यर्थः। अनन्तरम् अनशनेन तपसा इति उक्तम्। वानप्रस्थाश्रमिणः पुनः अत्यधिकं तपः आचरन्ति, अशनादिकं नैव कुर्वन्ति। विशेषरूपेण वानप्रस्थाश्रमिणः उपवासादिकम् आचरन्ति। अतः तपसा उपवासादिना एतं परमात्मानं विविदिशन्ति, वेत्तुमिच्छन्ति।
ज्ञातुमिच्छन्ति इत्यर्थः। वेदानवचनेन अनशनम् अनशनं नाम किम्? अनशनं नाम पूर्णरूपेण भोजनस्य त्यागः इति न अर्थः। भोजने संकोचः, अल्प आहार स्वीकरणम्, बहु आहार स्वीकरणं न। अतः यतः बहु आहार स्वीकरणेन तपः कर्तुं न शक्यते, निद्रादिकम् आगच्छति। अतः यावदाहारस्वीकरणेन शरीरस्वास्थ्यं तिष्ठति, जपादिकर्म कर्तुं शरीरे शक्तिर्भवति, तावान् आहारः स्वीकरणीयः। अत्यधिकम् आहारः न भवेत् वानप्रस्थाश्रमिणाम् इति उच्यते। अत्र वेदानुवचनादीनि कर्माणि विविधिषूणाम् अनुष्ठेयानि भवन्ति, तेषां ज्ञानाङ्गत्वं प्रतीयते। एवञ्च वेदादीनाम् अध्ययनेन गृहस्थाश्रमिणां यज्ञदानादिकर्मणा एवं वानप्रस्थाश्रमिणां पुनः अनशनतपादिकर्मणा किमुपलभ्यते इति चेत् परमात्मानं वेदितुम् इच्छन्ति। अतः एवञ्च तेषां ज्ञानाङ्गत्वं प्रतीयते, तेनैव तेषां मुक्तिः इति नार्थः। ज्ञानसम्पादने यदङ्गं वर्तते तदर्थम् एतानि अनुष्ठानानि क्रियन्ते। एवञ्च किं भवति तेषां? ब्रह्मचारिणः निरन्तरं वेदस्य अध्ययनं करणीयम्। वेदाध्ययनेन किं भवति? अथवा शास्त्रादीनाम् अध्ययनं, वेदाध्ययनम् अनन्तरं पारायणादिकं भजनादिकम् इत्यादिकं सर्वं क्रियते। तेन अन्तःकरणशुद्धिर्भवति। ज्ञानसाधनार्थं या शुद्धिरपेक्षिता वर्तते सा शुद्धिः ब्रह्मचारिणां, गृहस्थाश्रमिणाम् एवं वानप्रस्थाश्रमिणाम् एवं भवति इति अत्र उक्तम्। सत्यतपो जपादीनि च इति ज्ञानाङ्गानि भवन्ति। सत्यवचनं तपोनुष्ठानं भगवदधिकृत्य कृष्णमन्त्रादि जपादिकं करणीयम्। एतानि सर्वाण्यपि ज्ञानाङ्गानि भवन्ति इति च शब्देन उक्तं सत्येन इति। सत्येन इत्यस्य अर्थः कः? सत्यभाषणेन इत्यर्थः। सत्यं ब्रूयात् प्रियं ब्रूयात्, न ब्रूयात् सत्यमप्रियं, प्रियञ्च नानृतं ब्रूयात्, एष धर्मः सनातनः इति मनुस्मृतोऽपि उक्तम्। अतः केवलं सत्यभाषणम् इति नार्थः, प्रियभाषणं भवेत्, सत्यं ब्रूयात् प्रियं ब्रूयात्। एषः परमात्मा परमेश्वरः इत्यर्थः तत्र। तदेव उक्तं सत्यतपोजपादीनि च सत्येन लभ्यस्तपदाह्येष आत्मा सम्यक् ज्ञानेन ब्रह्मचर्येण नित्यम् इति मण्डूकश्रुतोऽपि एतदेव उक्तम्। जप्येनैव च संसिद्ध्येत् ब्राह्मणः नात्र संशयः इति वर्तते। ब्राह्मणः संसिद्ध्येत् जप्येनैव, पूर्णरूपेण जपादिकं ब्राह्मणेन करणीयम्। ब्राह्मणः जप्येन मन्त्रजप्येन संसिद्ध्येत्। संसिद्ध्येत् इत्यस्य कृतार्थो भवेत्। ब्राह्मणः प्रतिदिनम् उत्थाय गायत्री मन्त्रादि जपं तेन आचरणीयम्। कुतः? कुर्यादन्यं न वा कुर्यात् मैत्रो ब्राह्मण उच्यते इति वर्तते। यः ब्राह्मणः वर्तते सः अन्यत् यागादिकम् इत्यादिकं करोति वा न वा, तस्य आनुकूल्यं वर्तते वा न वा, परन्तु प्रतिदिनं प्रातरुत्थाय स्नानादिकं विधाय अनन्तरं प्रतिदिनं गायत्री मन्त्रस्य जपः करणीयः। कुर्यात् अन्यदपि यदि शक्तिरस्ति कुर्यात्, न वा कुर्यात्। कर्तुं शक्तिर्नास्ति चेत् मास्तु, परन्तु मैत्रो ब्राह्मण उच्यते। मैत्रः इत्यस्य अर्थः कः?
विश्वामित्रसम्बद्धः मित्रः मे नामग्रहणे नामैकदेशग्रहणम् इति वर्तते। विश्वामित्र इत्यत्र मित्रशब्दः वर्तते, अतः नामग्रहणे नामैकग्रहणम् इति वर्तते। अतः एकदेशस्य ग्रहणेन मित्रशब्देन विश्वामित्रः इत्यर्थः। मैत्रः नाम विश्वामित्रसम्बद्धं गायत्री सम्बद्धः गायत्री मंत्रः तस्य जपः। सूर्यान्तर्गत मित्रः सूर्यः वर्तते, परन्तु सूर्यसम्बद्धमन्त्राः बहवः सन्ति। मित्रः यद्यपि सूर्यान्तर्गत भगवन्तम् एव गायत्री मंत्रेण सह जपं करोति। ध्येयः सदा सवितृमण्डल मध्यवर्ती नारायणः सरसिजासन सन्निविष्टः केयूरवान् मकरकुण्डलवान् किरीटी हारी हिरण्मय वपुः धृतशङ्खचक्रः इति सूर्यमण्डलान्तर्गतस्य पद्मासने उपविष्टस्य केयूरादिभूषणेन सहितस्य नारायणस्यैव ध्यानं तदानीं मनसि तथैव आकल्पनीयं। गायत्री मंत्रस्य जपकाले यदा गायत्री मंत्रः अस्माभिः अनुसिन्धीयते, जपस्य अनुष्ठानम् आरभ्यते, तदानीम् अस्माकं हृदयप्रदेशे सूर्यमण्डलं स्वीकृत्य तदन्तः पद्मासने उपविष्टः नारायणः ध्येयः सदा सवितृमण्डलमध्यवर्ती नारायणः सरसिजासन सन्निविष्टः। सरसिजासनं पद्मासनं, पद्मासने सन्निविष्टः। केयूरवान् मकरकुण्डलवान्, कुण्डलं धृतवान्, केयूरं धृतवान्। किरीटी हारी, हारं धृतवान्। धृतशङ्खचक्रः, शङ्खचक्रादि आयुधं धृतवान् वर्तते इति अस्माकं हृदये तादृशपुरुषं प्रकल्प्य तं दृष्ट्वा जपः करणीयः। कथं जपः करणीयः इति चेत् तस्य एवं चक्षुषि निमील्य हृदये एतादृश वासनामयमूर्तिः इति उच्यते। संस्कारमूर्तिः इति उच्यते। सा मूर्तिः कीदृशी मूर्तिः? सा मूर्तिः वासनामूर्तिः। ज्ञातं वा? वासनामूर्तिः अर्थात् अस्माभिः मनसा एव इयं मूर्तिः कल्पिता वर्तते। कुत्र दृष्टम्? एकस्मिन् पत्रे चित्रे कुत्रापि दृष्ट्वा तदेव पुनः चक्षुषि निमील्य अनन्तरं तच्चित्रं मनसि एव प्रकल्पयेत्। तां मूर्तिं वयं वासनामूर्तिः इति ब्रूमः। वासनामूर्तिः एव भगवान् न, वासनामूर्तिः एव भगवान् न। चित्रे मूर्तिः भवति, तत्र कृष्णः भवति। कृष्णस्य जपकाले कृष्णस्य मूर्तिं दृष्ट्वा अस्माकं मनसि संस्कारः जायते। अनुभवजन्यं ज्ञानं स्मृतिः। अनुभवः प्रत्यक्षरूपेण दर्शनम्, अनुभवजन्यं ज्ञानं संस्कारः, संस्कारजन्यं ज्ञानं स्मृतिः भवति। स तु संस्कारः अस्माकं मनसि वर्तते। अतः जपकाले उडुपी श्रीकृष्णं दृष्ट्वा एवं कृष्णस्य दर्शनं करणीयं सम्यक्। अनन्तरं चक्षुषः निमीलनानन्तरं सा मूर्तिः अस्माकं मनसि आगच्छति। सा मूर्तिः का? वासनामूर्तिः, वासना संस्कारमूर्तिः। सा मूर्तिः भगवान् न। सा मूर्तिरपि जडा, जडात्मिका मूर्तिः। तत्र भगवतः सन्निधानं वर्तते इति ज्ञातव्यम्। ज्ञात्वा एवं पद्मासनादिकं विधाय अस्माभिरपि भूर्भुवः स्वः
तत्सवितुर्वरेण्यं भर्गो देवस्य धीमहि धियो यो नः प्रचोदयात् इति वक्तव्यं भवति। तत्र किमुच्यते? मैत्रो नाम एतदेव विश्वामित्रसम्बद्धमन्त्रः। पञ्चसु स्थलेषु तस्य यतिः वर्तते, अर्थात् स्थापनं भवेत्। ऊ स्थापनं, भूर्भुवः स्वः स्थापनं, किञ्चित् कालपर्यन्तं व्यवधानम् आवश्यकम्। तत्सवितुर्वरेण्यं पुनः स्थापनं, भर्गो देवस्य धीमहि स्टाप्, धियो यो नः प्रचोदयात् पुनः स्टाप्। एवं पञ्चसु स्थलेषु व्यवधानं कृत्वा अनन्तरं मन्त्रस्य जपः। कुतः एवं करणीयं भवति? तदानीं मन्त्रस्य योऽयमर्थः वर्तते तामर्थं स्वीकृत्य या संस्कारमूर्तिः अस्माकं हृदये प्रतिष्ठिता वर्तते तस्यां मूर्तौ एतेषां मन्त्राणाम् अर्थसमन्वयः करणीयः। तदेव जपो नाम, ध्यानं नाम किम्? एतदेव। एवं करणीयम्। कथं करणीयम्? ऊ इति उक्त्वा स्टाप् करणीयम्। तदानीं किं चिन्तनीयम्? आचार्यैः ऋग्भाष्ये उच्यते ओम् ओमित्यशेषगुणोन्नद्धः सकलगणपरिपूर्णत्वम् इति ओङ्कारस्य अर्थः इति लिखितवन्तः। ॐ अतः ॐ इत्युक्त्वा अस्यां मूर्तौ सूर्यमण्डलमध्यवर्ती नारायणः वर्तते इति या मूर्तिः प्रकल्पिता तस्यां मूर्तौ सकलगुणपरिपूर्णः वर्तते। सकलगुणपरिपूर्णत्वम् ओङ्कारः वदति इति अयम् अत्र उपस्थितः नारायणः हृदये सकलगुणपरिपूर्णो वर्तते इत्यालोच्य भूर्भुवः स्वः इति वर्तते। भूः भुवः स्वः इत्यस्य अर्थः कः इत्यालोच्य तत्र समन्वयः करणीयः। ॐ ओमित्यशेषगुणोन्नद्ध पूर्णो भूतिवरो नित्यम् अनन्तसुखः, पूर्णः भूतिवरः अनन्तसुखः इति भूः भुवः स्वः इत्यस्य अर्थः। अनन्तरं गायत्री मन्त्रं तत् तत्सवितुर्वरेण्यम् इति वर्तते। तत् तत् नाम सर्वत्र व्याप्तम् इत्यर्थः। सवितुः सूयते सकल जगज्जन्मादिकर्ता इत्यर्थः। वरेण्यं वरयितुम् अयं योग्यः, अतः वरेण्यः, वरणीयः अतः वरेण्यः। भर्गः भरणगमनशीलत्वात् भर्गः, स एव जगद्बिभर्ति स एव अस्माकं ज्ञानं प्रददाति इति अयं भर्गशब्दवाच्यः इति एकैकं शब्दं स्वीकृत्य तस्य यः अर्थः वर्तते इति ज्ञात्वा तादृश अर्थानाम् अत्र हृदये यां मूर्तिं वयं कल्पितवन्तः तस्यां मूर्तिं दृष्ट्वा अन्तः एव अन्तश्चक्षुषि एव तत् दृष्ट्वा बाह्ये किमपि न वयं दर्शनं कुर्मः, दृष्ट्वा तत्र समन्वयः करणीयः। तदानीं किं भवति? अस्माकं बाह्ये किं किं भवति इति न ज्ञायते, बाह्यचिन्ता गच्छति। तदानीं तत्रैव समन्वयं कर्तुं प्रयतते सः। बहवः अर्थाः सन्ति, अतः एकैकमपि अर्थं स्वीकृत्य एकस्मिन् एकदा यदि गायत्री मन्त्रः कथ्यते तदा एकः अर्थः तत्र समन्वयः करणीयः, पुनः अपरः अर्थः समन्वयः करणीयः।
पुनः स एव अर्थः पुनः तत्र संस्थापनीयः। एवं क्रमेण दशवारं यदि मुखेन मन्त्रः वक्तव्यम् इति नास्ति नियमः। त्रिविधरूपेण मन्त्रस्य कथनम् इति वर्तते। एवं मनसि उपांशुः अनन्तरम् उच्चस्वरेण कथनम्। उच्चस्वरेण कथ्यते दशवारम् इति चेत् फलं भवति। उपांशुरूपेण यदि कथ्यते तर्हि दशवारं शतसङ्ख्याकजपकरणस्य यत् फलं तत् फलम् उपलभ्यते। मनसि यदि एवं क्रमेण मन्त्रमुच्चार्य तदर्थं स्मृत्वा तत्र यदि समन्वयः क्रियते तर्हि केवल दशवारम् एवं करणेन एकसहस्रसङ्ख्याकस्य जपस्य यत् फलं भवति तत् फलं भवति। अर्थः नैव तथा नास्ति नियमः, तथा नास्ति नियमः। एकः एव अर्थः, एकः अर्थः भवेत् दशवारं, स एव अर्थः पुनः पुनः तद्दृष्ट्वा चिन्तनीयं। तदानीं किं भवति, अस्माकम् अन्यान्यशास्त्रीयविचाराः अपि तत्र आगत्य तत्र भगवति समन्वयः भवति। तदेव ध्यानम् इत्युच्यते, तदेव ध्यानं भवति। परन्तु तदा तदा क्रियते एवं ध्यानम्, अर्थात् खण्डस्मृतिः धारणा स्यात्, अखण्डा ध्यानमुच्यते। खण्डशः स्मरणं भवति तदानीम्, अर्थात् यः कोऽपि ओ भो स्वामिनः महाराज इति आगच्छति, तदानीम् उत्थानं भवति, स्मरणं नश्यति, पुनः स्मरणार्थं पुनः प्रयत्नम्। एवं खण्डस्मरणं यदि भवति तर्हि धारणा इत्युच्यते। धारणा इत्यस्य अन्योपि अर्थः वर्तते। पूर्णरूपेण भगवान् यः वर्तते, पूर्णरूप पूर्णा या भगवतः मूर्तिः वर्तते, ब्रह्माण्डव्यापी भवति सा मूर्तिः। यतः एवमुच्यते, 14 लोकाः सन्ति। ब्रह्मणः मूर्तौ एव, विग्रहे एव 14 लोकाः सन्ति। अत्र कटिप्रदेशात् उपरि भूः, भुवः, स्वः, महः, जनः, तपः, सत्यम् इति ऊर्ध्वलोकाः कटिप्रदेशात् ऊर्ध्वभागे वर्तन्ते। कटिप्रदेशात् अधोभागे अतल वितल सुतल तलातल रसातल पाताल इति लोकाः अधोभागे वर्तन्ते। अतः ब्रह्मणः मूर्तिं दृष्ट्वा मनसि परिकल्प्य एकैकस्य पादस्य स्मृतिः यदि क्रियते, एकैकस्य अवयवस्य यदि ध्यानं क्रियते तर्हि खण्डस्मृतिः इति उच्यते। खण्डशः स्मृतिः, भगवदवयवानां खण्डशरूपेण यदि स्मरणं क्रियते तर्हि धारणा इत्युच्यते। अखण्डरूपेण भगवतः स्मरणं यदि क्रियते तर्हि ध्यानमित्युच्यते। परन्तु तथा स्मरणकाले खण्डशः पादं दृष्ट्वा पादस्य स्मरणकाले एव अस्माभिः भगवतः अयं पादः वर्तते, कथं वर्तते अयं पादः इति चिन्तनीयम्। तदानीं कथं चिन्तनीयम्, भगवान् वामनावतारं स्वीकृतवान्, तस्मिन् प्रसंगे बलिना त्रिपादरूपेण या भूमिः बलिना दत्ता तत् स्वीकृत्य भगवान् त्रिविक्रमरूपं स्वीकृत्य एकेनैव पादेन ब्रह्माण्डकटाहपर्यन्तं विस्तृतवान्। तदानीं ब्रह्माण्डकटाहस्य भेदः समजनि बहिः आगतः पादस्य अग्रभागः
कटाहात् बहिः गतः तदानीं साक्षात् चतुर्मुखब्रह्मा तद्दृष्ट्वा ओ भगवतः पादः अत्र समागतः वर्तते इति दृष्ट्या स्वकमण्डलमध्ये जलं स्वीकृत्य पादाभिषेकं कृतवान् तदेव उदकं गङ्गानदी इति उच्यते यदा पादस्य स्मरणं क्रियते तदानीम् इयं कथा स्मरणीया अनन्तरम् अहल्यायाः उद्धरणमपि रामावतारकाले अयमेव पादः अहल्याम् उद्धृतवान् वर्तते अयमेव पादः इति रूपेण एकैकम् अवयं स्वीकृत्य सर्वत्र पादविषये किं लिखितं वर्तते तत्सर्वं विचार्य पूर्णरूपेण तत्रैव मनः स्थापनीयः तदेव ध्यानं भवति अन्यत्र चिन्तनं न भवति तदानीम् अतः मैत्रो ब्राह्मण उच्यते इति उक्तम् अत्र मैत्रः नाम मित्रसम्बद्धः मन्त्रः मैत्रः गायत्री मन्त्रः गायत्री मन्त्रस्य पठनं करणीयम् इति उच्यते जप्येन इति उक्तं ब्राह्मणः जप्येन मन्त्रजप्येन संसिद्ध्येत् संसिद्ध्येत् इत्यस्य कृतार्थो भवेत् इत्यर्थः अग्निहोत्रादिकं पुनः अग्न्यादिकम् अन्यत् अग्निहोत्रादिकं पुनः गृहस्थः करोति गृहस्थः अग्निहोत्रादिकं करोति मैत्रः इत्यस्य सूर्यसदृशः सूर्यदेवता देवतौ सूर्यसदृशः सूर्यदैवतौ इत्यन्ये इति लिखितम् अत्र सः सूर्यसदृशः वर्तते सूर्यदेवताकः इति अन्ये एवं वदन्ति नारदादीनाम् इति भूमादिकरणे विस्फुटीभावी तद्विद्धि तदनन्तरं यद्वर्तते तस्य अर्थः अत्र लिख्यते अनन्तरं किमुक्तम् जप्येनैव च संसिद्धि ब्राह्मणो नात्र संशयः कुर्यादन्यन्नमा कुर्यान् मैत्रो ब्राह्मणो उच्यते इत्यादि स्मृतेश्च तत्त्ववित् प्रसङ्गः खलु ज्ञानहेतुः तदेव उच्यते ज्ञानं प्रति कः हेतुः तत्त्ववित् प्रसङ्गः तत्त्वविदां प्रसङ्गः अत्र उक्तं कथं तत्त्ववित् कः यः तत्त्वं जानाति सः साधुः सज्जनः तत्त्ववित् भवति तत्प्रसङ्गः अर्थात् तस्य सम्बन्धः अस्माकं भवेत् इत्यर्थः यदा ज्ञानिनां समागमः भवति तदानीम् एव ब्रह्मसूत्रादीनाम् अध्ययनं कर्तुं शक्यते तदेव तत्त्ववित् प्रसङ्गः इति उच्यते अन्यथा किं भवति बहूनां समागमे सत्यपि तेषां यदि ज्ञानं न भवति तर्हि कथं वा पठितुं शक्यते न पठितुं शक्यते अतः तत्त्ववित् प्रसङ्गः अध्ययनं प्रति कारणं भवति इति उच्यते अनन्तरम् उच्यते यदि सोऽपि उपलब्धः नारदादीनां सनत्कुमारादिप्रसङ्गेन ब्रह्मजिज्ञासा दर्शनात् समीचीनम् उच्यते इदानीं नारदः आसीत् नारदस्य ज्ञानमावश्यकम् आसीत् तदानीं किं सञ्जातं सनकादयः तत्र समागताः भागवते पद्मपुराणे एतत् भागवतमाहात्म्ये उच्यते किल नारदः अतीव प्रयत्नं कृतवान् कथं वा भक्तेः तथा वैराग्यादीनां यौवनं कथं वा जायते किं करणीयम् इति चिन्तयन् इतस्ततः अटन् गङ्गातीरं प्रति आगत्य अनन्तरं बद्रीक्षेत्रं प्रति आगतवान् तदानीं सनकसनन्दनादयः तत्र समुपलब्धाः तदेव उच्यते अत्र तत्त्ववित् प्रसङ्गः तत्त्वविदां सनकादीनां सम्बन्धः
तदानीं नारदस्य सञ्जातः। तेन किं प्रयोजनं? सनककुमारं प्रसङ्गेन ब्रह्मजिज्ञासादर्शनात्। तदानीं ब्रह्मजिज्ञासां नारदः कृतवान्। अतः तेषां सम्बन्धः भवेत्। यदि सम्बन्धः न भवति कथम् अस्माभिः पठितुं शक्यते? शक्यते। अनन्तरं किं करणीयम् इति उच्यते। ज्ञानी पुनः उपलब्धः अध्ययनार्थं। यदि ज्ञानी उपलभ्यते अस्माभिः किं करणीयं भवति इति उच्यते। तद्विद्य प्रणिपातेन परिप्रश्नेन सेवया उपदेक्ष्यन्ति ते ज्ञानं ज्ञानिनस्तत्त्वदर्शिनः इति गीतायाम् एव उक्तम्। तद्विद्य प्रणिपातेन परिप्रश्नेन सेवया। तद्विद्धि एतद्विजानीहि प्रणिपातेन तस्य नमस्कारादिकं कृत्वा पुनः पुनः सेवां विधाय परिप्रश्नेन। परिप्रश्नेन इत्यस्यापि तदेव अर्थः। पुनः पुनः अनेन यदुच्य तत्समीपे एतावत् अध्येतुम् अहम् अत्यन्तम् उत्सुकोऽस्मि इत्यादि द्वारा तं तस्मिन् उपसत्यं विधाय अनन्तरं तत्र ज्ञानं सम्पादयेत् इति वर्तते। गीतायामेव एतदुक्तं वर्तते। तद्विद्धि हे अर्जुन, गुरूणां निकटं गत्वा प्रणिपातः इत्यस्य पुनः आत्मसमर्पणादिकं करणीयम् इति वर्तते। परिप्रश्नः नाम तत्त्वविषये जिज्ञासा भवेत्। अनन्तरं सेवा करणीया। एवञ्च ब्रह्मज्ञानं सम्पादयितुं शक्यते इति। तदानीं ज्ञानिगणाः किं कुर्वन्ति? ज्ञानोपदेशं कुर्वन्ति इति स्मृतौ एव एतत् उक्तं वर्तते। अनन्तरं तद्विद्य प्रणिपातेन परिप्रश्नेन सेवया उपदेक्ष्यन्ति ते ज्ञानं तत् स्मृतिभ्यश्च काम्यकर्माणि अनित्यफलानि तद्यथा इह कर्मचितो लोकः क्षीयते एवमेव अमुत्र पुण्यचितः लोकः क्षीयते इति छान्दोग्यश्रुतेः। अतः अत्र एतदुच्यते इदानीं काम्यकर्माणि कुर्मः वयं। काम्यकर्म कृत्वा ज्ञानं सम्पादयितुं किं शक्यते वा इति चेत् तन्न शक्यते इति उच्यते। अत्र कर्मचितः तद्यथा कर्मचितः लोकाः तदेव पुण्यचितः स्वर्गादिरपि। तद्यथा इह कर्मचितः लोकः क्षीयते। कर्मचितः लोकः दुर्गादिः क्षीयते, नाशं प्राप्नोति। काम्यकर्माणि विधाय अस्माभिः यत् सम्पादितं वर्तते तत्सर्वं विनष्टं भवति। दुर्गादिः इति उच्यते। दुर्गादिः नाम राज्यादिकमपि काम्यकर्मणा सम्पादयितुं शक्यते, परन्तु तदपि नष्टं भवति। अनन्तरं तदेव पुण्यचितः लोकः। तद्यथा इह कर्मचितः लोकः क्षीयते एवमेव अमुत्र पुण्यचितः लोकः क्षीयते। बहु यज्ञादिकं विधाय ज्योतिष्टोमे स्वर्गकामो ज्योतिष्टोमः स्वर्गकामो यजेत इति वर्तते। स्वर्गेच्छुः पुरुषः ज्योतिष्टोमयागं करोति, तत् कृतवान्, पुण्यं लब्धम्, एवञ्च स्वर्गः उपलब्धः। परन्तु सोऽपि स्वर्गः लोकः क्षीयते, नाशं भवति। अर्थात् अस्माकं स्वर्गात् पुनः पुण्यसमाप्त्यनन्तरं पतनं भवति इति छान्दोग्यश्रुतेः। अतः ब्रह्मैव तु ज्ञानैकगम्यम्। एतद् अवश्यम् अस्माभिः द्रष्टव्यम्। ब्रह्मैव तु ज्ञानैकगम्यम्। ब्रह्मा पुनः काम्यकर्मणां करणेन अन्यकर्मणां करणेन ब्रह्म न प्राप्नोति। ब्रह्मणः प्राप्तिस्तु ज्ञानैकगम्यम्। केवलं ज्ञानगम्यः
ज्ञानेनैव परं पदम् इति वर्तते। तदेव वर्तते। तमेवं विदित्वातिमृत्युमेति नान्यः पन्था विद्यते अयनाय। अयनाय मोक्षाय अन्यः पन्थाः न विद्यते, अन्यः मार्गः न वर्तते। तमेवं विदित्वा अतिमृत्युमेति, तमेवं एवं विदित्वा तस्य ज्ञानं सम्पाद्य अतिमृत्युमेति, अतिमृत्युनामकम् इमं संसारं सः अतिक्रामति। तदा भगवद्ज्ञानेन। तदेव चतुर्थाध्याये तदुच्यते। ओम तदधिगमे उत्तरपूर्वागयोः अश्लेषविनाशौ तद्व्यपदेशात् ओम इति चतुर्थाध्याये ब्रह्मसूत्रं वर्तते। तत्र उच्यते तदधिगमे यदा ब्रह्मज्ञानम् अस्माकं भवति, ब्रह्म अपरोक्षज्ञानं जायते, तदानीमेव सञ्चितकर्मणां पूर्णरूपेण नाशः भवति। प्रारब्धकर्मस्य तु प्रारब्धकर्मः कर्म तो भोगेनैव प्रारब्धकर्मणः निवृत्तिः। प्रारब्धकर्मणो अन्यस्य ज्ञानादेव परीक्षयः। अतः प्रारब्धकर्मणः अन्यस्य यदा ज्ञानं जायते, भगवद्गीतायां श्रीकृष्णः एतदेव उक्तवान्। किमुक्तवान् भगवद्गीतायां श्रीकृष्णः? यथाग्निः भस्मसात् कुरुते ज्ञानाग्निः सर्वकर्माणि भस्मसात् कुरुते अर्जुन। यथेद्धांसि समिद्धोऽग्निः भस्मसात् कुरुते अर्जुन, ज्ञानाग्निः सर्वकर्माणि भस्मसात् कुरुते तथा इति उक्तम्। अतः यदा ज्ञानाग्निः जायते तदा सर्वेषां कर्मणां विनाशः भवति इति उक्तम्। ब्रह्मैव ज्ञानगम्यं परीक्ष्य लोकान् कर्मचिदान् ब्राह्मणो निर्वेदमायात् नास्त्यतकरकृतेन तद्विज्ञानार्थं सगुरुमेवाभिगच्छेत् समित्पाणि श्रोत्रियं ब्रह्मनिष्ठम् इति मण्डूकश्रुतौ अपि एतदेव उच्यते। किमुच्यते अत्र? परीक्ष्य मुण्डकोपनिषत् परीक्ष्य लोकान् कर्मचिदान् ब्राह्मणः निर्वेदमायात्। कर्मचिदान् लोकान् परीक्ष्य कर्मणा संपादितान् लोकान् समीक्ष्य सम्यक् लोकान् परीक्ष्य अर्थात् एते लोकाः अनित्याः इति अनित्यान् वीक्ष्य तेषु कर्मसु ब्राह्मणः अर्थात् वेदाभ्यासरतः ब्राह्मणः निर्वेदं प्राप्नुयात्, वैराग्यं प्राप्नुयात्। तादृशकर्मणि मनसः प्रणिधानं न भवेत्, तत् न कर्तव्यम्। ननु परमात्मलोकोऽपि कर्मभिः लभ्यः स्यात्। अतः तानि तदर्थम् अनुष्ठेयानि चेत् तत्राह नास्त्यकृतकृतेन इति उक्तम्। अकृतः वैकुण्ठलोकः नित्यलोकः। अकृतः नाम न कृतः, कृतिना निर्मितः न, अकृतः नित्यः लोकः। कः? वैकुण्ठः। अकृतः नित्यलोकः वैकुण्ठः कृतेन, कृतेन अर्थात् कर्मणा, अनित्येन कर्मणा न लभ्यते, न नैव प्राप्नोति। यतः कार्यकारणयोः वैमुख्यस्य विद्यमानत्वात्। यत् कर्म आचरति तत् अनित्यं वर्तते, लोकः वैकुण्ठलोकः नित्यं वर्तते। नित्यं वैकुण्ठलोकं कथं वा अनित्येन कर्मेण सम्पादयितुं शक्यते? नैव शक्यते इति उच्यते। किन्तु ज्ञानेनैव लभ्यः तयोः सारूप्यात्। ज्ञानमपि नित्यं भवति, अनन्तरं लोकोऽपि नित्यः। अतः नित्येनैव ज्ञानेन नित्य नित्यः कः? नित्यो नित्यश्चेतनश्चेतनानां नित्यः कः? भगवान्। तद्विषयकज्ञानं नित्यं भवति। तादृशनित्यविषयकज्ञानेन तदुच्यते। नित्येन ज्ञानेन इत्यस्य अर्थः कः? अस्माभिः ज्ञानं सम्पाद्यते, एवञ्च ज्ञानम् उत्पन्नं किल, कथं नित्यं भवति तत् ज्ञानम्? इति चेत् तथा न। ज्ञानं नित्यमित्यस्य नित्यविषयकज्ञानं। भगवान् नित्यः,
तद्विषयकं ज्ञानं नित्यज्ञानम् इत्युच्यते। नित्यज्ञानं नाम उत्पन्नं ज्ञानं न इति नार्थः, नित्यविषयकं ज्ञानम्। एवञ्च नित्यविषयकज्ञानेन अर्थात् ब्रह्मज्ञानेनैव मोक्षः भवति इत्यर्थः। तदु अत्रैव एतदपि उच्यते। ज्ञानं नाम किम्? तत्र श्रुतिः एवं वदति, विज्ञाय प्रज्ञां कुर्वीत इति वर्तते। किं? विज्ञाय प्रज्ञां कुर्वीत इति श्रुतिः। विज्ञाय इत्यस्य अर्थः कः? ज्ञानं सम्पाद्य। पुनः प्रज्ञां कुर्वीत इति वर्तते। प्रज्ञा नाम का? एवं चेत् अतः उच्यते विज्ञाय इत्यस्य ज्ञानं। ज्ञानं नाम एतादृश शास्त्रे वाक्यानि सन्ति किल, एतेषां वाक्यानां पठनेन वाक्यार्थज्ञानम् इति यदि भवति तत् ज्ञानं भवति। ज्ञातं वा? एवञ्च पठनेन यत् ज्ञानं जायते तत् ज्ञानं भवति। विज्ञाय अर्थात् ज्ञानं सम्पाद्य शास्त्रादीनाम् अध्ययनेन ज्ञानं सम्पाद्य अनन्तरं प्रज्ञां कुर्वीत इति वर्तते। प्रज्ञां कुर्वीत इत्यस्य अर्थः कः? प्रज्ञां नाम ध्यानं कर्तव्यम् इत्यर्थः। श्रुतिः वर्तते विज्ञाय प्रज्ञां कुर्वीत इति वर्तते। एवञ्च ज्ञानेन पुनः ज्ञानं करणीयं कथम् इति चेत् बहूनां शास्त्राणाम् अध्ययनेन यत् ज्ञानं सम्पाद्यते तेन ज्ञानेन किं भवति? ध्यानं कर्तुं शक्यते। कथं ध्यानं कर्तुं शक्यते इति चेत् यदा तदेव उक्तं, श्रोतव्यो मन्तव्यो निदिध्यासितव्यः। श्रवणं नाम केवलं श्रवणम् इति नार्थः अस्माकं भाषे। श्रवणं नाम सम्यक् रूपेण गुरोः सकाशात् शास्त्रस्य श्रवणम्। अस्माभिः पुनः अध्ययनं करणीयम्, अन्येषां प्रति पाठनम् इत्यादिकं सर्वमपि श्रवणे अन्तर्भूतम्। अनन्तरं किं भवति? आचार्यैः तन्त्रसारसङ्ग्रहे एवमुक्तम्, अग्नस्य श्रवणं श्रेष्ठम् अयुक्तेर्मननं तथा ध्यानं निश्चिततत्त्वस्य। ज्ञातम्? अग्नस्य श्रवणं श्रेष्ठम् अयुक्तेर्मननं तथा ध्यानं निश्चिततत्त्वस्य इति उक्तम्। एवं चेत् अस्य अर्थः कः? युक्तिः युक्तिभिः इदानीं अग्नः आसीत्, किमपि ज्ञानं नासीत्।
स तु बहुवारं श्रोतव्यं भवति। अनेकवारं श्रुत्वा श्रुत्वा गुरोः समीपं गत्वा एतदेव उक्तं किल, तद्विद्धि प्रणिपातेन एवं क्रमेण गुरोः समीपं गत्वा सम्यक् ज्ञानं प्राप्य पुनः तस्य अध्ययनं कृत्वा अन्येषां कृते पाठनादिकं करणीयम्। तदानीं किं भवति, अन्यान्यशास्त्राणां दर्शनानां पठनेन अस्माकं दर्शने ये विषयाः निरूपिताः तेषु विषयेषु मध्ये संशयाः समुत्पद्यन्ते। तदानीं किं करणीयं, मननं करणीयम्। मननकरणं नाम किम्, एवं चक्षुषी निमील्य अन्तः एव स्मरणं न यदि तथा स्मर्तुं प्रवृत्तिं करोति निद्रा आगच्छति। तथा न, मननं नाम युक्त्या पुनः पुनः विचारणं, ज्ञानिनां समीपं गत्वा तत्र तत्र प्रश्नादिकं करणीयम्, उत्तरं ग्रहणीयम्। एवं क्रमेण विचारविमर्शनं यत् क्रियते तदेव मननम् इत्युच्यते। तदानीं किं जायते, ध्यानं निश्चिततत्त्वस्य तत्त्वस्य निश्चयः भवति मननेन। इदम् इत्थं तत्त्वम् इदमित्थं वर्तते, कथं वर्तते, सर्वोत्तमः भगवान् विष्णुः, तस्य उपरि यः कोऽपि नास्ति, सः निर्दुष्टः, सकलवेदैकप्रतिपाद्यः, अनादिनित्यः सः, जगज्जन्मादिकर्ता स एव वर्तते इत्यादि यत् ज्ञानं शास्त्रेषु उक्तं तस्मिन् ज्ञाने अस्माकं संशयः न भवति, यः कोऽपि संशयः न भवति। विचार मननं सञ्जातम्, एवञ्च तत्त्वं निश्चितं स्यात्, अनन्तरं ध्यानं कर्तुं शक्यते। तदेव उक्तं, विज्ञाय प्रज्ञां कुर्वीत। विज्ञाय श्रोतव्यो मन्तव्यो इति वर्तते किल, तदुभयं विधाय विधाय ध्यानं करणीयम्। तदेव कुत्र उच्यते, श्रोतव्यो मन्तव्यो निदिध्यासितव्यः इति अत्र उच्यते। एतत् सर्वम् उक्तम् अत्र। निदिध्यासितव्यः इति अनेन शब्देन अत्र विधीयते इति उच्यते। निदिध्यासितव्यः इत्यस्य अर्थः कः, आचार्यैः तन्त्रसारे उक्तम्। आचार्यैः किमुच्यते, निदिध्यासितव्यः इत्यस्य उपासना इत्यर्थः। उपासना करणीया, सा उपासना च द्विविधा, शास्त्राभ्यासस्वरूपिणी, ज्ञानरूपा परा चैव, तदङ्गं धारणादिकम् इति उक्तम्। उपासना उपासना इत्यस्य निदिध्यासितव्यः इत्यस्य अर्थः कः, उपासना। अनुव्याख्याने न्यायसुधायाम् अनुव्याख्याने एतदुच्यते, सा उपासना च द्विविधा, द्विविधा उपासना वर्तते। शास्त्राभ्यासस्वरूपिणी एका, ध्यानरूपा परा चैव अन्या वर्तते, ध्यानरूपा उपासना। तदंगं धारणादिकं, ध्यानस्य अंगं धारणादिकं सर्वं ध्यानस्य अंगं भवति इति उक्तम्। एवञ्च तत्रापि पुनः उच्यते, उपासना नाम ध्यानम् एका उपासना भवति, शास्त्राभ्यासस्वरूपिणी इति वर्तते। ध्यानादपि ध्यानादपि अष्टोत्तरशतम् अधिकं फलं प्राप्यते शास्त्राभ्यासस्वरूपिणी उपासना। एकं शिष्यं स्वीकृत्य एतत् सर्वं सञ्जातम्, इदानीं पाठः न, इदानीम् अस्माभिः यत् क्रियते किल, इदानीम् अयम् उपासनाख्य शास्त्राभ्यासस्वरूपिणी न, इदानीम् आरम्भे यत् कर्तव्यं श्रोतव्यम् इति वर्तते किल, तद् इदानीं क्रियते। सर्वं निश्चितं, तत्त्वमपि निश्चितं भवति। अनन्तरं मध्वाचार्यैः अन्यैः चैतन्यमहाप्रभुभिः तादृशैः ज्ञानोपदेशः कृतः किल, शिष्याणां कृते बोधनं कृतं किल, तत् शास्त्राभ्यासस्वरूपिणी उपासना एव।
आरब्धा तत्तु उपासना एव भवति तत् शास्त्राभ्यासस्वरूपिणी शिष्यान् योग्यान् शिष्यान् स्वीकृत्य तं प्रति यदि उपदेशः क्रियते तस्य ध्यानादपि अष्टोत्तरशतं फलम् उपलभ्यते इति उक्तम् उपलभ्यते अत्यधिकं भवति ध्यानं ध्यानमपि कर्तव्यं भवति निश्चिततत्त्वस्य ध्यानं भवति धारणादिकं तस्य ध्यानस्य अङ्गं भवति हा ध्यानानन्तरं किं भवति समाधिः इत्युक्तम् समाधिमध्ये पुनः द्वैविध्यं वर्तते नैव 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 निर्विकल्पक सविकल्पक समाधिः इति न असंप्रज्ञात समाधिः संप्रज्ञात समाधिः इति यस्य ध्यान प्रसंगे यस्य पुरुषस्य ध्यानं सः करोति परन्तु प्रतिदिनं किं करोति सः प्रातरुत्थाय स्नानादिकं कृत्वा जपादिकं कृत्वा देवदर्शनादिकं कृत्वा सः एकत्र पद्मासनं स्वीकृत्य अथवा स्वस्तिकासने उपविश्य ध्यानं करोति सः तस्य पुनः स्नानादि आचरणम् अवश्यं करणीयं भवति संप्रज्ञात समाध्यवस्थापन्नस्य पुरुषस्य तस्य किं भवति यदा ध्यानमग्नः भवति तस्य तत्त्वं निश्चितं वर्तते प्रातरारभ्य सायं पर्यन्तं ध्यानं करोत्येव परन्तु यदि बहिः प्रदेशे विशेषरूपेण शब्दादिकम् आगच्छति तदानीं मनसि भग्नता उत्थाय ओ किं वा संवृत्तम् इति विचारयति तत्र न गच्छति तत्र स्पर्शः नास्ति परन्तु भङ्गः भवति यस्य पुरुषस्य समाध्यवस्थायां सहस्रबेरीतडादिकं कृतेपि भङ्गः ध्यानस्य भङ्गः न भवति सः असंप्रज्ञातसमाधौ स्थितः अत एव शमीकऋषिः शृङ्गेः पिता शमीकऋषिः यदा परीक्षित् राजा आगतवान् तदानीम् असंप्रज्ञातसमाध्यावस्थायां सः स्थितः सः ब्राह्मणः ऋषिः तस्य पुनः स्नानादि नित्यान्निकादिकं यद्वर्तते तस्य चिन्ता नास्ति एकवारम् अन्तः गच्छति चेत् सः सप्तदिनपर्यन्तं नैव बहिरागच्छति सहस्रबेरायताडनादिकं यदि क्रियते तस्य उत्थानं न भवति प्रज्ञा एव बहिःप्रज्ञा न भवति तत् असंप्रज्ञातसमाध्यवस्था इति उच्यते शमीकऋषिः तथा अकरोत् तथैव अयमपि एवमेव ध्रुवः आसीत् ध्रुवः किं कृतवान् नारदैः यश्च मन्त्रः वासुदेवद्वादशाक्षरमन्त्रः उपदिष्टः तं मन्त्रं स्वीकृत्य तस्य अर्थं ज्ञात्वा तादृश नारदादिना दत्ता या मूर्तिः तादृशमूर्तिं वासनामयमूर्तिं हृदये प्रकल्प्य तत्रैव मग्नः सन् निरन्तरं वासुदेवमूर्तेः ध्यानं कुर्वन्नासीत् साक्षात् भगवान् वासुदेवः एव पुरतः आगत्य स्थितवान् बहिरागमनं न ज्ञायते तत् असंप्रज्ञातसमाधि तदानीं भगवान् एव तद् हृदयान्तर्गतमूर्तिं सः लोपयामास लोपं चकार तदानीम् अत्यन्तं भीतमनः ध्रुवः किं संवृत्तम् अत्र मूर्तिः आसीत् कुत्र गता इति बहिरागतवान् बहिः दृश्यति सैव मूर्तिः बहिः तिष्ठति आसीत् अस्माभिः तदा उच्यते शिवः तदानीं तत्र ब्रह्मा आसीत्
चतुर्मुखब्रह्मः आसीत्। चतुर्मुखब्रह्मणः हृदये भगवतः दर्शनम् अस्य सञ्जातं शिवस्य। अतः तद्दृष्ट्वा तत्रैव मनः निक्षिप्य तस्यैव नमस्कारादिकं कुर्वन्नासीत्। यदा दक्षप्रजापतिरागतः तदानीं तन्मनसि अहङ्कारः आसीत्। यत्र अहङ्कारः अवतरति तत्र भगवान् न तिष्ठति। यद्यपि दक्षप्रजापतिः योग्यतादृष्ट्या शिवादपि न्यूनः दक्षः। अतः यदि शिवः दक्षप्रजापतिं प्रति नमस्कारं कर्तुम् उद्युक्तो भवति तर्हि दक्षप्रजापतेः नमस्कारः न गुहाशयायैव न देहमानिने भागवते उक्तम्। तदन्तर्गत भगवतः एव नमस्कारः करणीयः। यतः शिवः उन्नतः देवः वर्तते। अतः सः दक्षप्रजापतिं प्रति नमस्कारं कर्तुं योग्यो न। यदि नमस्कारः क्रियते तर्हि तदन्तर्गतस्य भगवतः एव करणीयं स्यात्। परं पश्यति तत्र भगवान् एव नास्ति, अहङ्कारेण समाविष्टः सः। अतः किं कृतवान्? अत्र पश्यति चतुर्मुखब्रह्मा वर्तते, तस्मिन् हृदये भगवान् अत्यन्तं स्फुरति। अतः तद्दृष्ट्वा तत्रैव निमग्नः दक्षप्रजापतिं प्रति नमस्कारं न चकार। अतः क्रुद्धः सन् शापं ददौ सः। एवमस्ति। अतः अस्माभिः भागवते उक्तं किमुच्यते इति चेत् यः पुरुषः इदानीं मां प्रति आगत्य भवन्तं प्रति आगत्य नमस्कारं कुर्वन्ति, तस्मिन् प्रसङ्गे अयं नमस्कारः न केवलं मदन्तर्गतस्य भगवतः वर्तते इति दृष्ट्या नारायण नारायण इति वक्तव्यम्। अर्थात् त्वया योऽयं नमस्कारः विहितः स तु न मम, मदन्तर्गत नारायणाय अयं नमस्कारः इति अहं भावयामि इत्येव चिन्तनं भवेत्। तद्विहाय नमस्कारं करोति, आगच्छतु, कुतो वा सङ्कोचः, पादौ स्वीकरोतु, सम्यक् अत्रैव शिरः निक्षिप्य नमस्कारं करोतु, अहं सर्वमपि अनुग्रहं करोमि इति यदि अहङ्कारेण यदि तस्यैव नमनं कृतम् इति यदि जानाति तर्हि नमस्कारकर्ता वर्तते किल, सः अशुद्धो भवति। अन्यैः तस्य स्पर्शनं न करणीयं, तस्यापि अशुद्धिः भवति तदानीम्। अतः सः गृहं गत्वा सचेलं स्नानमाचरेत् इति वर्तते। सवस्त्रं स्नानं करणीयं तेन शुद्ध्यर्थम्। अतः अहङ्कारभरितं पुरुषं प्रति नमस्कारः नैव विहितः। परीक्ष्य लोकान् कर्मचितो ब्राह्मणो निर्वेदमायात् नास्त्यकृतकृतेन तद्विज्ञानार्थं सगुरुमेवाभिगच्छेत् समित्पाणिः श्रोत्रियं ब्रह्मनिष्ठम् इति उक्तम्। अतः किं कृतं? तद्विज्ञानार्थं सगुरुमेवाभिगच्छेत्। अतः गुरुं प्रति गच्छेत्। गुरुं प्रति गमनकाले शास्त्राभ्यासस्य करणार्थं गुरुं प्रति गमनकाले कथं गन्तव्यं नाम समित्पाणिः, पाणौ समित् करे समित् स्वीकृत्य गन्तव्यं भवति। अर्थात् हे गुरो, भवद्भिः यदि यज्ञादिकं क्रियते तर्हि अहम् एतादृशरूपेण समिदादिकम् आहर्तुम् अहं समर्थः। अहं समिदादिकम् आनीय भवतां सेवां कर्तुम् अहम् उद्युक्तोऽस्मि। अतः मां शिष्यत्वेन भवान् स्वीकरोतु इति प्रार्थनार्थं हस्ते समिदादिकं तत् समित् न केवलं समित्, गुरुः यद्यदिच्छति तत्सर्वं स्वीकृत्य किञ्चित् स्वीकृत्य गन्तव्यं भवति इति उक्तं तत्र। अतः समित्पाणिः
श्रोत्रियं ब्रह्मनिष्ठम् अन्यान्य गुरुं प्रति न गच्छेत् श्रोत्रियो भवेत् श्रोत्रिय नाम वेदाध्ययनादिकं शास्त्राध्ययनादिकं गुरुमुखेन तेन कृतं स्यात् परंपरा तस्यापि भवेत् इदानीम् अस्माकं पुनः पेजावरस्वामिनः वर्तन्ते तेषां गुरवः विद्यामन्यतीर्थाः तेषां गुरवः एवं क्रमेण मध्वाचार्यपर्यन्तम् अस्माकं सम्प्रदायः वर्तते अध्ययनस्य एवं श्रोत्रियं ब्रह्मनिष्ठं ब्रह्मणे तस्य शक्तिर्भवेत् भक्तिर्भवेत् यदि धनादि स्वीकर्तुं ब्रह्मणि भक्तिर्नास्ति भगवती श्रीकृष्णे भक्तिर्नास्ति केवलं धनं सम्पादनीयं कः मार्गः इत्यालोच्य शास्त्रपठनं क्रियते पाठनं क्रियते धनम् उपलभ्यते इति दृष्ट्या यदि सः शास्त्राणि वक्तुं प्रवर्तते तदानीं तस्य ब्रह्मनिष्ठत्वं नास्ति भगवत्प्रीति सम्पादनार्थं सः पाठनादिकं न करोति कुतः करोति धनार्थं करोति अतः ब्रह्मनिष्ठं श्रोत्रियं प्रति समिदादिकं स्वीकृत्य गच्छेत् इति तद्विज्ञाय स गुरुमेवाभिगच्छेत् समित्पाणि श्रोत्रियं ब्रह्मनिष्ठम् अक्षय्यानन्दसुखञ्च सत्यं ज्ञानमनन्तं ब्रह्म आनन्दो ब्रह्मेति व्यजानात् इति तैत्तिरीयश्रुतौ एतदेव उक्तम् अक्षय अनंत सुखम अक्षय अनंत सुख स्वरूपम किम भगवद्रूपम भगवान श्रीकृष्ण हरि नारायण विष्णु कीदृश अनंत सुख स्वरूप तदेव उक्तम भूर्भुवस्वः इत्यस्य पूर्णो भूतिवरो अनंत सुखो यद् व्याहृतिरितः पूर्णो भूतिवरो अनंत सुखः पूर्णः भूः भूतिवरः यद्यदैश्वर्यं जगति दृश्यते सर्वस्मादपि ऐश्वर्यात् ऐश्वर्यतमः कः भगवान् श्रीकृष्णः पूर्णो भूतिवरो अनन्तसुखः अनन्तसुखस्वरूपः अतः स्वः इति उच्यते भगवन्तः तदेव अत्र उक्तम् अक्षय्य अनन्तसुखं च सत्यं ज्ञानम् अनन्तम् इति उक्तम् आनंदो ब्रह्मेति व्यजानात् ब्रह्म इत्यस्य अर्थः कः इति चेत् आनंदो ब्रह्मेति व्यजानात् आनन्दः एव ब्रह्मा इति व्यजानात् जानीयात् ज्ञानं भवेत् भवतां ब्रह्म इत्यस्य अर्थः कः इति चेत् आनन्दः एव ब्रह्मा पूर्णानन्दस्वरूपः वर्तते इति नित्यज्ञानादिगुणकञ्च तदेव उक्तम् अन्यत्रापि उक्तं नित्यज्ञान गुणादिकं भगवति वर्तते वा इति चेत् परास्य शक्तिर्विविधैव श्रूयते स्वाभाविकी ज्ञानबलक्रिया च इति उक्तं तदेव उक्तं स्वाभाविकी ज्ञानबलक्रिया च इति परास्य शक्तिर्विविधैव श्रूयते अस्य शक्तिः भगवतः शक्तिः परावर्तते अत्यन्तं श्रेष्ठा वर्तते भगवतः शक्तिः स्वाभाविकी ज्ञानबलक्रिया च इति उक्तम् ज्ञानस्य तत्र विशेषरूपेण भगवत्समीपे त्रिविधा शक्तिर्वर्तते ज्ञानशक्तिः ज्ञानशक्ति इत्यस्य किम् उच्यते संवित् शक्तिः इति उच्यते अनन्तरं ज्ञानबलशक्तिः इत्यस्य संधिनी शक्तिः इति उच्यते क्रियाशक्तिः इति वर्तते क्रियाशक्तिः इत्यस्य किम् उच्यते आह्लादिनी शक्तिः इति उच्यते एतत् सर्वं स्वाभाविकी वर्तते अन्यायत्वं न अन्यं प्रति तपः कृत्वा वररूपेण एतादृश्यः शक्तयः भगवतः कृते न समागताः अयमेव भगवान् अन्यान् प्रति वरं ददाति न वरं अतः अयमेव वरदः
अन्यान् प्रति वरं ददाति इति अयं वरदः न अन्यात् वरं स्वीकरोति अतः स्वाभाविकी ज्ञानबलक्रिया च इति उक्तम् इत्यादि श्वेता एवं भावग्राह्यम् अनीडाख्यम् इत्यपि उक्तम् एतत् सर्वं पुनः टीकायां स्पष्टतया उक्तमस्ति हम्म, मोक्षधर्मे अपि एवमुक्तम् इति लिखितम् दानेनैव लभ्यः सारूप्यात् इति उक्तं किल दानेनैव भगवान् लभ्यते ब्रह्मैव तद् ज्ञानैकगम्यम् इति उक्तं किल परीक्ष्य लोकान् कर्मचितान् ब्राह्मणो निर्वेदमायाचिते ज्ञाने लभ्यते इति उक्तम् अत्र ज्ञानेन लभ्यते इत्यस्य महाभारते एवमुक्तम् इति उच्यते महाभारते किमुक्तम् इति चेत् मृगैर् मृगैर्मृगाणां ग्रहणं पक्षिणां पक्षिभिर्यथा गजानाञ्च गजैरेवं ज्ञेयं ज्ञानेन गृह्यते इति उक्तम् ज्ञातं वा इदानीं प्राक्तनकाले किं कुर्वन्ति स्म अन्येषां मृगाणां ग्रहणार्थं मृगाणाम् एव उपयोगः क्रियते स्म तदानीम् अन्येषां मृगाणां ग्रहणार्थं ये मृगाः अस्माभिः पोषिताः सन्ति तान् मृगान् तत्र प्रेष्य अन्येषां मृगाणां ग्रहणं भवति तद्वदेव पक्षिणां पक्षिभिर्यथा पक्षिणां ग्रहणमपि एवमेव यश्च पक्षी अस्माकं समीपे वर्तते तं पक्षिम् अन्यत्र प्रक्षिप्य स तु पक्षी अन्यं पक्षिणम् आहूय प्रददाति तथैव गजैः गजानां तत्र अस्माभिः पोषितगजाः ये सन्ति तैरेव अन्येषां गजानां ग्रहणं क्रियते अतः तद्वदेव ज्ञेयं ज्ञानेन गृह्यते तद्वदेव ज्ञानेनैव परं पदम् अतः ज्ञानं सम्पाद्य भगवद्विषयकज्ञानेनैव भगवान् प्राप्नोति गजैर्यथा गजानां ग्रहणं भवति तद्वदेव भगवद्विषयकज्ञानेनैव भगवतः प्राप्तिः अन्येन कर्मणा भगवत्प्राप्तिर्न भवति इति तत् समीचीनतया उक्तम् ज्ञानञ्च गुरूपसपत्ति लभ्यम् इत्याह तद्विज्ञानार्थं सगुरुमेव अभिगच्छेत् इति तत्सर्वादिकम् उक्तम् ज्ञानबलक्रिया च इति तदपि उक्तम् अनन्तरं सर्वस्य अन्यत् भावग्राह्यम् अनीडाख्यम् इत्यादिकं पुनः तत्र तत्र उच्यते तदनन्तरं पश्यामः भावग्राह्यं तदपि श्वेताश्वतरोपनिषदि एव उक्तं सर्वस्य शरणं सुहृत् अर्थात् पराक्शक्ति वर्तते भगवान् मे भावग्राह्यम् अनीडाख्यम् इति वर्तते सः भगवान् सर्वेषां कृते अयं बन्धुः वर्तते अयमेव आश्रयः वर्तते अनीडाख्यं तस्य पुनः निकेतः नास्ति सः अनिकेतः अर्थात् भगवान् अत्रैव तिष्ठति इति न सर्वत्र व्याप्तो वर्तते विभुः वर्तते इत्यर्थः तस्य अतः
कथं तस्य वशता कथम् इति चेत् केवलया भक्त्या एव भगवान् अस्माकम् उपलभ्यते इति उक्तम्। सर्वस्य शरणं सुहृत्, सर्वस्य शरणं सुहृत् स एव तादृशः भगवान् वर्तते। तस्य वशीकरणं पुनः भक्त्या भवति इति तदपि अत्र भावग्राह्यं मनीडाख्यम् इत्यादि श्वेताश्वतरोपनिषत् नित्यसुखदत्वं च संपीठस्थं ये यजन्ति धीरा तेषां सुखं शाश्वतं नेतरेषाम् इति गोपालन उपनिषदुक्तेः। गोपालनीय उपनिषदः व्याख्यानं कृतवान् किल अयम्, अतः तत्रापि एतदुक्तम् इत्युच्यते। हरये नमः।